मरीसीतमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभ सुदभा पद्मनाभ प्रजापतिः अमृद्युः सर्वदृक्सिंहः सन्दादा सन्धिमान् शिरः अजो दुर्मर्षणशास्ता विसृतात्मा सुरारिः गुरुर्गुरुदमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वासस्पतिरुदारदी अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्षः सहस्रपात् आवर्धनो निवृत्तात्मा संवृतः सम्भ्रमर्दनः अहः संवर्धको वह्नि रनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वसृक् विश्वभुक् विभुन् सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छ्रुषि सिद्धार्थसिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानः विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप शिबिभिष्टप्रकाशनः ओजस्तेजो तुदिधर प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रः सन्द्रांशुर्भास्करत्युदी अमृतांशुद्भवो भानुससबिन्दुः सुरेश्वरः औषधं जगदसेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाद भवनभावनो नलः कामः कामकृत्कान्त कामप्रदप्रभुः युहादिकृत्युगावर्धो नैकमायो महासनः अदृश्यो व्यक्तरूपः सहस्रजितनन्दजे इष्टो विशिष्टः शिखण्डी नगिशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रदित प्राणदो वासवानुजः अभां निधिरधिष्ठान अप्रमत्त प्रतिष्ठितः स्कन्दस्कन्दतरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेव पुरन्दरः असोहस्तारणस्तार शूरः सौरिर्जनेश्वरः अनुकूलः सदा वर्ध भत्मी भत्मनिवेशनः भत्मनाभो अरविन्दाक्ष भत्मगर्भः शरीरभृत् महर्तिरुद्धो वृद्धात्मा महाशेषा गरुडध्वजः अदुलसरभो भीमः समयञ्जो हविर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विशरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाबाहो वेगवानमिदासनः।